अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवापि रक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवापि रक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मदेवाभिरक्षन्तु भवन्तः सर्वदेव हि